वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। अद्य ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्य द्वितीय पाठ्यांशमादाय अहम् अध्यापयामि। अस्मिन् पाठ्यांशे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संक्षेपेण वदामि। प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानामपि प्रगृह्य संज्ञा सिद्धिः। अप्लुताद् अप्लुते इत्येतत् कर्तव्यमेव। अग्नि इत्यत्र प्लुतस्य असिद्धत्वात् तत्कालत्वात् प्रगृह्य संज्ञा सिद्ध्यति। अतः अणोप्रगृह्यस्यानुनासिकः इति अनुनासिकपर्युदासः सिद्ध्यति। कार्यकालपक्षे त्रिपाद्यां प्रगृह्य संज्ञाशास्त्रमेव परं प्लुतशास्त्रं पूर्वम्। अतः प्लुतस्य कथमसिद्धत्वमिति शंका। अग्नि इत्यत्र कथं प्रगृह्य संज्ञा, कथम् अनुनासिकत्व वारणम्। यथोद्देशपक्षाश्रयेण दोषवारणं क्रियते। अनन्तरं ईदूदे द्विवचनं प्रगृह्यमिति सूत्रे किम् ईदूदेत् संज्ञि अथवा द्विवचनं संज्ञि इति विचारः। प्रथमपक्षे ईदादयः यद्विवचनम् इत्यर्थलाभः भवति। द्वितीयपक्षे ईदाद्यन्तं यद्विवचनम् इत्यर्थलाभः भवति। ईदादयो द्विवचनं प्रगृह्याः इति चेत् अन्त्यस्य विधिः इति वार्तिकम्। पचेते इति इत्यादौ प्रगृह्य संज्ञायाः असिद्धिः दोषः अस्मिन् प्रथमपक्षे। ईदाद्यन्तं द्विवचनं प्रगृह्यमिति चेत् एकस्य विधिः। अयं द्वितीयपक्षः। द्वितीयपक्षेपि कश्चन दोषः अस्मिन्नेव वार्तिके उक्तः। कथं खट्वे इति इत्यादौ दोषः भवति। दोषः इत्युक्तौ प्रगृह्य संज्ञायाः असिद्धिरेव दोषः। अनन्तरम् ईदाद्यन्तं यद्विवचनान्तं तत् प्रगृह्यमिति तृतीयकल्पः। अस्मिन् तृतीयकल्पे पचेते इति खट्वे इति इत्यादौ प्रगृह्य संज्ञायाः सिद्धिर्भवति, न दोषः। परन्तु अस्मिन् तृतीयपक्षे कश्चन दोषः। ईदाद्यन्तं द्विवचनान्तम् इति चेत् लुकि प्रतिषेधः इति वार्तिकम्। कुमार्योरगारं कुमार्यगारम् इत्यत्र प्रगृह्य संज्ञायाः आपत्तिः दोषः। सप्तम्याम् अर्धग्रहणं ज्ञापकं प्रत्ययलक्षण प्रतिषेधस्य इति वार्तिकम्। अर्धग्रहण करण प्रयुक्त गौरवं तृतीयपक्षे, अतः तृतीयपक्ष परित्यागः। ईदादिभिः द्विवचनं विशेषयिष्यामः। ईदाद्यन्तं यद्विवचनं तदन्तं शब्दस्वरूपं प्रगृह्यमिति चतुर्थपक्षः। कुमार्यगारम् इत्यत्र दोषवारणम् अर्थात् प्रगृह्य संज्ञायाः वारणम्। परन्तु अस्मिन् चतुर्थपक्षे कश्चन दोषः आशङ्क्यते। अशुक्ले वस्त्रे शुक्ले समपद्येताम् शुक्ल्यास्ताम् इत्यत्र प्रगृह्य संज्ञा प्रसंगः दोषः। अतः चतुर्थपक्षोऽपि दुष्टः। तस्मादस्तु स एव मध्यमः पक्षः इति भाष्यम्। ईदाद्यन्तं यद्विवचनं तत् प्रगृह्यं भवति इति द्वितीयपक्ष एव आश्रीयते। इदानीम् अस्य पाठस्य उपोद्घातमधिकृत्य संक्षेपेण अहं वदामि।
गतपाठ्यांशे प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानामपि प्रगृह्यसंज्ञा सिद्ध्यति इति प्रतिपादितम्। परन्तु एकं स्मर्तव्यम् अस्माभिः, यदि प्लुतः सिद्धः स्यात् तर्हि अतोरोरप्लुतादप्लुते इति सूत्रे अप्लुतादप्लुते इत्येतत् न कर्तव्यं भवति। यतः तत्र अतः अति इति विशेषणद्वयेनैव तत्र उत्ववारणसम्भवात् अप्लुतादप्लुते इति नावश्यकं। कस्मिन् पक्षे? सिद्धः प्लुतः स्वरसन्धिषु इति पक्षे। तर्हि इदानीं प्लुतस्य असिद्धत्वम् उच्यते किल इत्युक्तौ इदं समाधानम्, अयि भोः अप्लुतादप्लुते इत्येतत् कर्तव्यमेव इति। अनन्तरम् इदानीम् अग्नी इत्यत्र प्लुतः असिद्धः इति कृत्वा द्विमात्रत्वं सम्भवतीति कृत्वा दीर्घकालत्वात् तत्रापि ईदुदे द्विवचनं प्रगृह्यमिति सूत्रेण प्रगृह्यसंज्ञा सिद्ध्यति। अतः अणोप्रगृह्यस्यानुनासिकः इति अप्रगृह्यस्येति पर्युदासात् अत्र अनुनासिकप्रतिषेधः सिद्ध्यति। तर्हि अत्र एकः पूर्वपक्षः क्रियते। कार्यकालं संज्ञापरिभाषमिति पक्षे संज्ञाशास्त्राणां विधिप्रदेशेषु उपस्थितिः इति कृत्वा इदम् ईदुदे द्विवचनं प्रगृह्यमिति शास्त्रं त्रिपाद्याम् अणोप्रगृह्यस्यानुनासिकः इति विधिप्रदेशे उपस्थितम्। एवञ्च किं जातं, प्रगृह्यसंज्ञाशास्त्रमेव परं सञ्जातं, प्लुतशास्त्रं पूर्वं सञ्जातं त्रिपाद्याम्। एवञ्च प्लुतशास्त्रस्य कथं वा असिद्धत्वं भवति? असिद्धत्वं वक्तुं नैव शक्यते। एवञ्च अग्नि इत्यत्र दीर्घकालत्वाभावात् कथं प्रगृह्यसंज्ञा सिद्ध्यति? प्रगृह्यसंज्ञायाः अभावे अणोप्रगृह्यस्येति अप्रगृह्यस्य इति पर्युदासः कथं प्रवर्तते? कथं अनुनासिकत्वं वार्यते इत्युक्तौ यथोद्देशपक्षाश्रयेण अयं दोषः वार्यते। यथोद्देशं संज्ञापरिभाषम्। अस्मिन् पक्षे यथोद्देशपक्षे संज्ञापरिभाषाशास्त्राणां स्वस्मिन्नेव स्थले स्थितिः इति कृत्वा ईदुदे द्विवचनं प्रगृह्यमिति शास्त्रं यत्र पठितं तत्रैव वर्तते इति कृत्वा सपादसप्ताध्यायी स्थत्वमेव तस्य शास्त्रस्य इति कृत्वा प्रगृह्यसंज्ञाशास्त्रदृष्ट्या इदं त्रिपादीस्थं शास्त्रं प्लुतशास्त्रम् असिद्धमिति कृत्वा दीर्घकालत्वं सम्भवतीति कृत्वा ईदुदेति सूत्रेण प्रगृह्यसंज्ञा सिद्ध्यतीति कृत्वा अणोप्रगृह्यस्येति अप्रगृह्यस्य इति प्रतिषेधः प्रवर्तते इति कृत्वा अनुनासिकत्वं न भवति इति वक्तव्यम्। अनन्तरं कश्चन विचारः प्रवर्तते। ईदुदे द्विवचनं प्रगृह्यमिति सूत्रे किम् ईदुदेत् संज्ञे भवति वा उत द्विवचनं संज्ञे भवति वा? प्रथमपक्षे अर्थात् ईदुदेत् संज्ञि यदि स्यात् तस्य द्विवचनं विशेषणमिति कृत्वा प्रथमपक्षे ईदादयः यद्विवचनम् इत्यर्थः लभ्यते। द्वितीयपक्षे द्विवचनं संज्ञि इति कृत्वा तस्य ईदादयः विशेषणमिति कृत्वा तदन्तविधौ ईदाद्यन्तं यद्विवचनम् इत्यर्थः लभ्यते। इदानीं पक्षद्वयमागतं। तत्र
इदं वार्तिकं प्रवर्तते ईदादयः द्विवचनं प्रगृह्याः स्युः इति चेत् अन्त्यस्य विधिः इति वार्तिकम्। वार्तिकस्वरूपमिदं पुनरेकवारं मया उच्यते ईदादयो द्विवचनं प्रगृह्य इति चेदन्त्यस्य विधिः इति। अस्मिन् पक्षे पचेते इति इत्यादौ प्रगृह्य संज्ञा अनापत्तिः दोषः। कथम्? अत्र आतां प्रत्ययः आते इति संजातः, ईदादयः द्विवचनं नास्ति, अतः अत्र प्रगृह्य संज्ञा न स्यात्। द्वितीयपक्षः ईदाद्यन्तं द्विवचनं प्रगृह्यमिति चेत् एकस्य विधिः इति वार्तिकम्। ईदाद्यन्तं द्विवचनं प्रगृह्यं स्यात् इति यद्युच्यते तदा यद्यपि पचेते इति इत्यत्र न दोषः, तत्र ईदाद्यन्तस्य द्विवचनस्य सद्भावात्, परन्तु खट्वे इति इत्यादौ दोषः भवति। खट्वे इत्यत्र एकार एव द्विवचनम्, एकारान्तं द्विवचनं नास्ति इति कृत्वा तत्र दोषः भवति। परन्तु वस्तुतः तत्र आद्यन्तवद्भावेन दोषः वार्यते इति भाष्ये उक्तम्, अत एव सिद्धान्ते द्वितीयपक्ष एव सिद्धान्तपक्षरूपतया स्वीक्रियते। भवतु इदानीम् अथवा इत्यादिना तृतीयकल्पः ईदाद्यन्तं यद्विवचनान्तं तत्प्रगृह्यमिति तृतीयकल्पः। इदानीं पचेते इति खट्वे इति इत्यादौ न दोषः, प्रगृह्यसंज्ञा सिद्ध्यति तत्र। कुतः? प्रथमोदाहरणं स्वीकुर्मः। पचेते इति इत्यत्र पचेते इति यः शब्दः वर्तते सः शब्दः ईदाद्यन्तः भवति, द्विवचनान्तोऽपि भवति। एवं खट्वे इति इत्यत्र खट्वे इति यत् शब्दस्वरूपं वर्तते तत् ईदाद्यन्तं वर्तते, द्विवचनान्तमपि वर्तते इति कृत्वा तत्रापि प्रगृह्यसंज्ञा सिद्ध्यति। परन्तु अस्मिन् कल्पे दोषप्रदर्शकतया एकं वार्तिकं प्रवृत्तम्, ईदाद्यन्तं द्विवचनान्तमिति चेत् लुकि प्रतिषेधः इति। कुमार्योः अगारं कुमार्यगारमिति षष्ठीतत्पुरुषसमासः। कुमारी अगारा इत्यत्र सुपोधातुप्रातिपदिकयोः इति सूत्रेण ओस् प्रत्ययस्य लुक् सञ्जातः। इदानीं भवद्भिः तृतीयपक्षे किमुक्तम्? ईदाद्यन्तं द्विवचनान्तं च यत् तत् प्रगृह्यसंज्ञकं स्यादिति। कुमारी इति शब्दः ईदाद्यन्तः वर्तते, प्रत्ययलोपे प्रत्ययलक्षणमिति शास्त्रेण द्विवचनान्तोऽपि अयं शब्दः भवति। अतः कुमारी अगारा इत्यत्र अस्मिन् तृतीयपक्षे प्रगृह्यसंज्ञापत्तिः दोषः। एतद् दोषवारकतया इदं वार्तिकं प्रवृत्तं सप्तम्यामर्धग्रहणं ज्ञापकं प्रत्ययलक्षणप्रतिषेधस्य इति। अत्र अयभोः यदि प्रत्ययलक्षणं प्रवर्तते तदा प्रत्ययलक्षणेन द्विवचनान्तता भवति कुमारी शब्दस्य, परन्तु ईदूतौ च सप्तम्यर्धे इति शास्त्रे अर्धग्रहणं ज्ञापकं भवति। प्रत्ययलक्षणम् अत्र यत्र लुक् भवति तत्र प्रत्ययलक्षणं नास्ति अस्मिन् सन्दर्भे, अथवा अस्मिन् सन्दर्भे प्रगृह्यसंज्ञायां प्रत्ययलक्षणं न प्रवर्तते इति। एवञ्च कुमारी अगारा इत्यत्र प्रगृह्यसंज्ञायां कर्तव्यायां प्रत्ययलक्षणं नास्ति इति कृत्वा, द्विवचनान्तता नास्ति इति कृत्वा अत्र प्रगृह्यसंज्ञायाः आपत्तिः नास्ति। तर्हि अस्मिन् कल्पे अर्धग्रहणकारणप्रयुक्तगौरवं दोषः तृतीयपक्षे। ईदूतौ च सप्तम्यर्धे इति अर्धग्रहणं कर्तव्यम्, अर्धग्रहणेन इदं ज्ञापनीयम्। अतः तृतीयपक्षोऽपि परित्यज्यते। चतुर्थपक्षः ईदादिभिः द्विवचनं विशेषयिष्यामः। ईदाद्यन्तं द्विवचनम् इति अर्थः फलति। तदानीं द्विवचनं शब्दस्वरूपस्य विशेषणं भवति। येन विधिस्तदन्तस्य इति तदन्तविधौ कः अर्थः लभ्यते? ईदाद्यन्तं यद्विवचनं तदन्तं यत् शब्दस्वरूपं तत् प्रगृह्यं स्यात् इति चतुर्थपक्षः लभ्यते। इदानीं कुमार्यगारमित्यत्र दोषः वार्यते।
अत्र ओस् इति द्विवचनप्रत्ययः, ईदाद्यन्तं द्विवचनम् अत्र नास्ति, अतः दोषः वार्यते। परन्तु अस्मिन्नपि पक्षे कश्चन दोषः आपादितः। अशुक्ले वस्त्रे शुक्ले समपद्येताम् इत्यर्थे शुक्ल्यास्तां, शुक्ली आस्ताम् इत्यत्र यणादेशः कृतः, शुक्ल्यास्ताम् इति प्रयोगः। शुक्ली आस्ताम् इत्यत्रापि अस्मिन् चतुर्थपक्षे प्रगुह्यसंज्ञापत्तिः दोषः। कथम्? अत्र शुक्ली इति शब्दः ईदाद्यन्तं यद्विवचनम् इत्युक्तौ शुक्ली ईकारः भवति, तदन्तं शब्दस्वरूपं शुक्ली इति शब्दः, अतः अत्रापि प्रगुह्यसंज्ञापत्तिः दोषः। अतः चतुर्थपक्षोऽपि दुष्टः इति कृत्वा भाष्यकारैः इदमुक्तं तस्मादस्तु स एव मध्यमः पक्षः इति। एवञ्च ईदाद्यन्तं यद्विवचनं तत् प्रगुह्यं भवति इति द्वितीयपक्ष एव आश्रीयते। अस्मिन् पक्षे न कोऽपि दोषः। तत्तत् पाठनिरूपणसन्दर्भे इदं मया स्पष्टीक्रियते। ईदूदे द्विवचनं प्रगुह्यम् इति सूत्रे तपरकरणात् कथं प्लुतानाम् ईकार ऊकार एकाराणां प्लुतानां कथं प्रगुह्यसंज्ञा सिद्ध्यति इति प्रश्नः आगतः। तत्र इदं समाधानमुक्तं पूर्वत्रासिद्धमिति शास्त्रेण सपादसप्ताध्यायीस्थे कार्ये कर्तव्ये त्रिपाद्यसिद्धा इत्युक्तत्वात् तत्र प्लुतस्य असिद्धत्वात् प्रगुह्यसंज्ञायां कर्तव्यायां प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् प्लुतानामपि प्रगुह्यसंज्ञा सिद्ध्यति इति प्रतिपादितम्। अयि भोः, तत्रैव इदमुक्तं सिद्धः प्लुतः स्वरसन्धिषु इति। यदि प्लुतः सिद्धः स्यात् तर्हि एकं लाघवमपि प्रतिपादितम्। अतोरोरप्लुतादप्लुते इत्यत्र अप्लुतादप्लुते इत्येतत् कर्तव्यं न भवति इति। कुतः? यदि प्लुतः सिद्धः भवति तर्हि तत्र पूर्वं ह्रस्वाकारः नास्ति, अनन्तरमपि ह्रस्वाकारः नास्ति। अतः अति इति तप्रकरणेनैव तत्र वारणसम्भवात् अप्लुतात् अप्लुते इति कर्तव्यं न भवति इति लाघवं प्रदर्शितं किल। इदानीं यदि प्लुतः असिद्धः स्यात् तर्हि तल्लाघवं नास्ति किल इत्युक्तौ इदमुक्तम् अप्लुतादप्लुते इत्येतत् कर्तव्यमेव इति समाधानम्। इदानीम् अयं प्रश्नः भवति, अयि भोः अग्नि इत्यत्र तत्र यदि प्लुतः सिद्धः स्यात् तर्हि कथं प्रगुह्यसंज्ञा इति। अयि भोः, इदं समाधानम् अस्माभिरुक्तं प्लुतः असिद्धः इति। एवञ्च अग्नि इत्यत्र सपादसप्ताध्यायीस्थे प्रगुह्यसंज्ञाकार्ये कर्तव्ये त्रैपादिकस्य प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् ईदूदे द्विवचनं प्रगुह्यमिति सूत्रेण प्रगुह्यसंज्ञा भवति। यदा प्रगुह्यसंज्ञा भवति तदा अणोप्रगुह्यस्यानुनासिकः इति अप्रगुह्यस्य इति पर्युदासात् अत्र अनुनासिकपर्युदासः प्रवर्तते, अनुनासिकत्वं न भवति। अग्नि इत्यत्र ईकारः निरनुनासिक एव पठ्यते, न कोऽपि दोषः। इदानीं कार्यकालपक्षमाश्रित्य कश्चन दोषः आपाद्यते। कार्यकालं संज्ञापरिभाषं, संज्ञा च परिभाषा च एतयोः समाहारः संज्ञापरिभाषं। कार्येण काल्यते स्वसन्निधिं प्राप्यते इति कार्यकालम्। अस्मिन् कार्यकालपक्षे संज्ञाशास्त्राणां विधिप्रदेशेषु उपस्थितिः, अतः तद्देशस्थत्वमेव संज्ञाशास्त्राणाम् इति अस्माभिः मन्तव्यम्। इदानीं किं भवति, इदम् ईदूदे द्विवचनं प्रगुह्यमिति सपादसप्ताध्यायीस्थं संज्ञाशास्त्रं त्रिपाद्याम् अणोप्रगुह्यस्यानुनासिकः इति शास्त्रे उपस्थितम्। अतः किं जातम्, अस्य प्रगुह्यसंज्ञाशास्त्रस्य सपादसप्ताध्यायीस्तत्वम् इदानीं नास्ति।
प्रथमाध्यायस्थत्वम् इदानीं नास्ति, किन्तु त्रिपादीस्थत्वमेव तत्रापि अणोप्रगृह्यस्यानुनासिकः इति विधिप्रदेशस्थत्वमेव अस्य प्रगृह्यसंज्ञाशास्त्रस्य वर्तते। इदानीं किं सञ्जातम्, एतस्य प्रगृह्यसंज्ञाशास्त्रस्य अपेक्षया प्लुतशास्त्रं पूर्वमेव सञ्जातं, परं नास्ति। प्रगृह्यसंज्ञाशास्त्रमेव परं सञ्जातम्। एवञ्च इदानीं प्रगृह्यसंज्ञाशास्त्रदृष्ट्या प्लुतशास्त्रस्य असिद्धत्वाभावात् अग्नि इत्यत्र प्लुतः असिद्धः न भवति। यदा असिद्धः न भवति तदा दीर्घकालत्वाभावात् ईदुदे द्विवचनं प्रगृह्यमिति सूत्रेण प्रगृह्यसंज्ञा न प्राप्नोति द्विमात्रत्वाभावात्। अतः यदा प्रगृह्यसंज्ञा नास्ति तदा अप्रगृह्यस्येति प्रतिषेधः अत्र न प्रवर्तते इति कृत्वा अणोप्रगृह्यस्य अनुनासिकः इति सूत्रेण अनुनासिकत्वापत्तिः दोषः ईकारस्य इति कार्यकालपक्षे अयं दोषः प्रस्तुतः महाभाष्ये। यथोद्देशपक्षमाश्रित्य अयं दोषः परिहृतः महाभाष्ये। यथोद्देशं संज्ञापरिभाषम् इति वर्तते किल, अयमपि पक्षः स्वीकृतः महाभाष्ये। व्याकरणशास्त्रे यथोद्देशपक्षः कार्यकालपक्षः इति पक्षद्वयमपि स्वीकृतम्। एवञ्च यथोद्देशपक्षस्य संक्षेपेण अयमर्थः उद्देशम् अनतिक्रम्य यथोद्देशम् इति। उद्देशः इत्युक्तौ उपदेशदेशः इत्यर्थः। तत्तच्छास्त्राणां यः उपदेशकालः उपदेशस्थानं वर्तते, उपदेशदेशः वर्तते, तत्रैव संज्ञाशास्त्राणां स्थितिः। संज्ञाशास्त्राणां विधिप्रदेशेषु गमनं नास्ति अस्मिन् पक्षे, स्वदेशस्थत्वमेव वर्तते। एवञ्च इदानीम् ईदुदे द्विवचनं प्रगृह्यमिति शास्त्रम् अणोप्रगृह्यस्यानुनासिकः इति त्रिपादीस्थशास्त्रे उपस्थितं नास्ति। अतः अस्य प्रगृह्यसंज्ञाशास्त्रस्य त्रिपादीस्थत्वं नैव वक्तुं शक्यते, किन्तु सपादसप्ताध्यायीस्थत्वमेव। एवञ्च सपादसप्ताध्यायीस्थे ईदुदे द्विवचनं प्रगृह्यमिति प्रगृह्यसंज्ञाशास्त्रे कर्तव्ये त्रिपादीस्थः प्लुतः असिद्ध एव भवति। एवञ्च यदा असिद्धः तदा दीर्घकालत्वात् प्लुतानामपि ईदुदे द्विवचनमिति सूत्रेण प्रगृह्यसंज्ञा सिद्ध्यति। एवञ्च अग्नि इत्यत्र प्लुतस्य असिद्धत्वात् दीर्घकालत्वात् ईकारस्य प्लुतात्मकस्य प्रगृह्यसंज्ञायाम् अप्रगृह्यस्य इति प्रतिषेधः प्रवर्तते। अणोप्रगृह्यस्य अनुनासिकः इति सूत्रेण अनुनासिकत्वं न भवति, निरनुनासिक एव सः प्रयोगः भवति। ईदुदे द्विवचनं प्रगृह्यमिति सूत्रस्य महाभाष्योक्तरीत्या कथम् अर्थः वक्तव्यः इति विचारः इदानीं प्रवर्तते। ईदुदे द्विवचनं प्रगृह्यमिति सूत्रे प्रगृह्यम् इति संज्ञावाचकं पदम्। यत्र कुत्रापि संज्ञाविधायकशास्त्रे एकं संज्ञावाचकपदं भवति, अपरञ्च संज्ञवाचकं पदमपि भवति। उदाहरणार्थं वृद्धिरादैच् इति सूत्रं स्वीक्रियताम्। तत्र वृद्धिः इति संज्ञावाचकं पदम्, आदैच् इति संज्ञवाचकं पदम्। एवमेव अदेङ्गुणः इति शास्त्रम्। अदेङ् इति संज्ञवाचकं पदं, गुणः इति संज्ञावाचकं पदम्। एवमेव अत्र ईदुदे द्विवचनं प्रगृह्यमिति शास्त्रे प्रगृह्यमिति संज्ञावाचकं पदमित्यत्र विप्रतिपत्तिः नास्ति, परन्तु किं संज्ञी इत्यत्र तु काचन विप्रतिपत्तिः। कुतः इत्युक्तौ तत्र ईदुदेत् द्विवचनम् इति पदद्वयं श्रूयते।
किम ईदूदेत् इति संज्ञि अथवा द्विवचनं संज्ञि इति। को विशेषः इत्युक्तौ विशेषः वर्तते। यदि ईदूदेत् संज्ञि भवति तदानीं द्विवचनमिति तस्य विशेषणं। विशेषणत्वे येन विधिस्तदन्तस्य इति तदन्तविधौ द्विवचनान्तं यत् ईदूदेत् इत्यर्थः लभ्यते, परन्तु द्विवचनान्तस्य ईदूदेतः असंभवात् तदन्तविधिः न प्रवर्तते। ईदादयः यद्विवचनम् इत्यर्थः लभ्यते। द्वितीयपक्षे यदि द्विवचनं संज्ञि स्यात् तदानीं तस्य ईदादयः विशेषणं विशेषणत्वात् येन विधिस्तदन्तस्य इति तदन्तविधौ ईदाद्यन्तं यद्विवचनम् इत्यर्थः लभ्यते। एवञ्च पक्षद्वयम् इदानीम् आगतम्। ईदूदेद्विवचनं प्रगृह्यमिति शास्त्रस्य कथं वा अर्थः वक्तव्यः इत्यत्र पक्षद्वयम् आगतं। प्रथमपक्षः ईदादयः यद्विवचनं तत् प्रगृह्यं स्यात् इति अर्थः। द्वितीयपक्षे ईदाद्यन्तं यद्विवचनं तत् प्रगृह्यं स्यात् इति अर्थः। प्रथमपक्षनिरूपणावसरे वार्तिककारैः इदं वार्तिकम् आरब्धम्। ईदादयो द्विवचनं प्रगृह्य इति चेदन्त्यस्य विधिः इति। ईदादयः द्विवचनं प्रगृह्याः स्युः इति प्रथमपक्षः उक्तः किल, तदानीम् अयं दोषः अन्त्यस्य विधिः। अन्त्यस्य ईकारस्य ऊकारस्य एकारस्य विधिः। यस्य आवश्यकता तस्य इत्यर्थः। अन्त्यस्य अपि विधिः प्रगृह्यसंज्ञा विधिः आवश्यकः इति। तत्र उदाहरणं दीयते मया। पचेते इति पचेथे इति एकं रूपं मया उच्यते इदानीं पचेते इति। पच धातोः लटि आत्मनेपद आतां प्रत्यये पच आताम् इति स्थिते कर्तरिषप् इति सूत्रेण शप् प्रत्यये पच आताम् इति स्थिते टित आत्मनेपदानां टेरे इति सूत्रेण टेरेत्वे पच आते इति जाते। आतोऽङ्यतः इति सूत्रेण तत्र आकारस्य ई आदेशे पच ईयु ते इति जाते। आद्गुणः इति सूत्रेण गुणे पचेयु ते इति जाते। लोपोव्योर्वलि इति सूत्रेण यकारलोपे पचेते इति रूपम्। एवं आथां प्रत्यये पचेथे इति रूपम्। प्रथमपुरुषद्विवचने पचेते इति, मध्यमपुरुषद्विवचने पचेथे इति। इदानीम् इदम् अस्माभिः द्रष्टव्यम्। अत्र आतां प्रत्ययः द्विवचनप्रत्ययः, स च आते इति रूपेण परिणामं प्राप्तः। एवञ्च अत्र एकारः द्विवचनं नास्ति। ईदादयो द्विवचनं प्रगृह्याः इति पक्षे एकारः यदि द्विवचनं स्यात् तदानीं प्रगृह्यसंज्ञा प्रवर्तते। अत्र एकारः द्विवचनं नास्ति, एकारान्तं द्विवचनं वर्तते। अतः अस्मिन् पक्षे पचेते इत्यस्य प्रगृह्यसंज्ञा न प्रवर्तते इति कृत्वा अन्त्यस्य विधिः। अन्त्यस्य आते आथे इति प्रत्यययोः अन्त्यस्य एकारस्य प्रगृह्यसंज्ञा विधेया भवति। अयि भोः, एकारस्य प्रगृह्यसंज्ञा विधानसामर्थ्यादेव पचेते पचेथे इत्यादावपि प्रगृह्यसंज्ञा भविष्यति इति वदामः इत्युक्तौ तथा वक्तुं नैव शक्यते। कुतः इत्युक्तौ एकारात्मकद्विवचनस्यापि लाभः वर्तते। एकारात्मकं द्विवचनं दृश्यते। कुत्र इत्युक्तौ खट्वे इति। तत्र खट्वा शब्दात् औ प्रत्यये तस्य शी आदेशे खट्वा इति जाते, आद्गुणे खट्वे इति जाते। अत्र
एकार एव द्विवचनम्। एवं मालाशब्दात् द्विवचने औङ्गी औङ्गापः इति सूत्रेण शी आदेशे माला ई इति जाते, आद्गुणे माले इति जाते, अत्र एकार एव द्विवचनम्। एवञ्च ईदादयो द्विवचनं प्रगृह्य इति पक्षे एकारस्य द्विवचनस्य अत्र लाभात् अत्र चारितार्थ्यं वर्तते इति कृत्वा एकारस्य द्विवचनस्य प्रगृह्यसंज्ञा सामर्थ्यकल्पना नैव वक्तुं शक्यते। अतः पचेते इति पचेथे इति इत्यादौ एकारात्मकद्विवचनस्य अभावात् प्रगृह्यसंज्ञानापत्तिः दोषः। इदानीं द्वितीयपक्षः आरभ्यते। द्वितीयपक्षः कः उक्तः अस्माभिः? ईदाद्यन्तं द्विवचनं प्रगृह्यं स्यादिति। अत्र दोषप्रदर्शकं वार्तिकम् आरब्धम् ईदाद्यन्तमिति चेत् एकस्य विधिः इति। ईदाद्यन्तं द्विवचनं प्रगृह्यं स्यादिति यद्युच्यते तर्हि एकस्य प्रगृह्यसंज्ञाविधिः आवश्यकः इति। प्रथमतः अमुं पक्षं पश्यामः। प्रथमपक्षे यः दोषः उक्तः पचेते इति पचेथे इति इत्यत्र प्रगृह्यसंज्ञानापत्तिः दोषः उक्तः प्रथमकल्पे। इदानीम् ईदाद्यन्तं द्विवचनं प्रगृह्यं स्यादिति द्वितीयकल्पे सः दोषः नास्ति। यतः एकारान्तं द्विवचनं भवति। आते आथे इति प्रत्ययद्वयम् एकारान्तं द्विवचनं भवति। अतः तत्र प्रगृह्यसंज्ञा सिद्ध्यति। परन्तु ईदाद्यन्तं द्विवचनं प्रगृह्यमिति कल्पे खट्वे इति माले इति इत्यादौ एकस्य प्रगृह्यसंज्ञा विधेया भवति। यतः खट्वा शब्दात् प्रथमाद्विवचने औ प्रत्यये औङ्गापः इति सूत्रेण तस्य शी आदेशे खट्वा ई इति जाते, आद्गुणे खट्वे इति रूपम्। अत्र एकार एव द्विवचनम्, एकारान्तं द्विवचनं नास्ति। अस्मिन् द्वितीयपक्षे ईदाद्यन्तं द्विवचनं प्रगृह्यं स्यात् इत्यर्थः उक्तः किल। अत्र एकारान्तं द्विवचनं नास्ति इति कृत्वा कथं प्रगृह्यसंज्ञा सिद्ध्यति? अतः एकस्य एकारस्य प्रगृह्यसंज्ञा विधेया इति अयं दोषः वर्तते। परन्तु वस्तुतः अयं दोषः नास्ति इति भाष्यकारैः अयं दोषः वारितः। न वा आद्यन्तवत्वात् इति वार्तिकेन अयं दोषः परिहृतः। आद्यन्तवदेकस्मिन् इति सूत्रेण योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् इति आद्यन्तवद्भावः उक्तः। अत्र एकारः एकः वर्णः अस्ति असहायः इति कृत्वा अन्तवद्भावेन अस्मिन् एकारे एकारान्तत्वम् आगच्छति। अतः एकारान्तं द्विवचनमित्युक्तावपि खट्वे इति माले इति इत्यादौ प्रगृह्यसंज्ञा सिद्ध्यति इति कृत्वा न कोऽपि दोषः, प्रगृह्यसंज्ञा सिद्ध्यति। अतः अयं पक्षः निर्दुष्टः इति तत्र अत्र प्रतिपादितः। इदम् अस्माभिः मनसि स्थापनीयम्। अन्ते अयं द्वितीयपक्ष एव सिद्धान्तपक्षतया स्वीकृतः इति। ईदाद्यन्तं यत् द्विवचनान्तं तत् प्रगृह्यं स्यात् इति तृतीयः कल्पः। इदानीम् ईदाद्यन्तं यत् द्विवचनान्तं तत् प्रगृह्यं स्यात् इति यद्यर्थः उच्यते तदानीं पचेते इति पचेथे इति इत्यादौ यद्यपि दोषः वार्यते, यतः पचेते इति शब्दः ईदाद्यन्तशब्दः, एवं पचेथे इति शब्दः ईदाद्यन्तशब्दः इति कृत्वा ईदाद्यन्तं भवति, पचेते इति शब्दस्वरूपं द्विवचनान्तमपि भवति। अतः अत्र प्रगृह्यसंज्ञा सिद्ध्यति। एवं खट्वे इति माले इति इत्यादावपि
प्रगृह्यसंज्ञा सिद्ध्यति। खट्वे इति शब्दः ईदाद्यन्तशब्दः द्विवचनान्तशब्दोऽपि भवति इति कृत्वा तत्रापि प्रगृह्यसंज्ञा सिद्ध्यति। इदम् अस्माभिः मनसि ध्यातव्यं। द्वितीयपक्षपरित्यागे किं बीजमिति। द्वितीयपक्षपरित्यागे आद्यन्तवद्भावः स्वीकृतः। खट्वे इति इत्यादौ प्रगृह्यसंज्ञा सिद्ध्यर्थम् आद्यन्तवद्भावः स्वीकृतः। सः आद्यन्तवद्भावः अस्मिन् तृतीयपक्षे नावश्यकः। कुतः इत्युक्तौ तत्र खट्वे इति इत्यादावपि ईदाद्यन्तं भवति इदं, द्विवचनान्तमपि भवति इदं शब्दस्वरूपं खट्वे इति। एवञ्च सहजतेव तत्र प्रगृह्यसंज्ञा सिद्धौ तत्र आद्यन्तवद्भावः अनावश्यकः इति इदमेव बीजं द्वितीयपक्षपरित्यागे तृतीयपक्षाश्रयणे। ईदाद्यन्तं यद्विवचनान्तं तत् प्रगृह्यं स्यात् इति तृतीयपक्षः। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रतः अयमर्थः कथं लभ्यते इत्युक्तौ द्विवचनं प्रत्ययः इति कृत्वा प्रत्ययग्रहणपरिभाषया द्विवचनान्तम् इत्यर्थः लभ्यते। द्विवचनान्तस्य ईदादयः विशेषणमिति कृत्वा येन विधिस्तदन्तस्य इति शास्त्रेण तदन्तविधौ ईदाद्यन्तं यद्विवचनान्तम् इति अर्थः लभ्यते। इदानीम् अस्मिन् पक्षे पचेते इति इत्यत्रापि प्रगृह्यसंज्ञा सिद्ध्यति, खट्वे इति इत्यत्रापि प्रगृह्यसंज्ञा सिद्ध्यति। परन्तु कश्चन दोषः भवति अस्मिन् कल्पे। कुमार्योः अगारं कुमारी अगारम् इत्यत्र षष्ठीतत्पुरुषसमासे कुमारी अगार इत्यत्र कुमारी शब्दः ईदाद्यन्तः भवति, द्विवचनान्तोऽपि भवति प्रत्ययलक्षणपरिभाषया। तत्र सहजतया ईकारान्तः अयं शब्दः प्रत्यय अत्र ओस् प्रत्ययस्य लुकृतः सुपोधातु प्रातिपदिकयोः इति सूत्रेण समासे। एवञ्च प्रत्ययलोपे प्रत्ययलक्षणमिति शास्त्रेण प्रत्ययलक्षण स्वीकारेण द्विवचनान्तत्वमपि अत्र वर्तते। एवञ्च ईदाद्यन्तं यद्विवचनान्तं शब्दस्वरूपम् इत्युक्तौ कुमारी इति शब्दस्वरूपं, तस्यापि अनेन सूत्रेण अस्मिन् तृतीयकल्पे प्रगृह्यसंज्ञापत्तिः दोषः। एवं वध्वोरगारं वध्वगारम् इत्यत्रापि वधू अगार इत्यत्र ओस् प्रत्ययस्य लुक् कृतः षष्ठीतत्पुरुषसमासे सुपोधातु प्रातिपदिकयोः इति सूत्रेण सुप्रत्ययस्य लुक् कृतः। अत्र वधू अगार इत्यवस्थायां वधू इति शब्दस्वरूपम् ईदाद्यन्तं भवति, प्रत्ययलोपे प्रत्ययलक्षणमिति शास्त्रेण द्विवचनान्तमपि भवति। एवञ्च अस्मिन् तृतीयकल्पे ईदूदे द्विवचनं प्रगृह्यमिति सूत्रेण अत्रापि प्रगृह्यसंज्ञापत्तिः दोषः। प्रगृह्यसंज्ञायां पुलतप्रगृह्या अचिनित्यमिति सूत्रेण प्रकृतिभावापत्तिः दोषः। प्रकृतिभावे च इको यणचि इति सूत्रेण यणादेशः न स्यात्, वध्वगारमिति रूपं न सिद्ध्येत्। ईदाद्यन्तं यद्विवचनान्तं तत् प्रगृह्यं स्यादिति तृतीयकल्पे कुमार्योरगारं कुमार्यगारं वध्वोरगारं वध्वगारम् इत्यत्र प्रगृह्यसंज्ञापत्तिः दोषः उक्तः। तादृशदोषवारणार्थम् एकः प्रयासः इदानीं क्रियते। ईदूतौ च सप्तम्यर्धे इति सूत्रे अर्धग्रहणज्ञापकत्वमाश्रित्य अयं दोषः वार्यते इति। प्रथमतः अत्र किं वार्तिकं वर्तते इति अहं वदामि। सप्तम्यामर्धग्रहणं ज्ञापकं प्रत्ययलक्षणप्रतिषेधस्य। ईदूतौ च सप्तम्यर्धे इति सूत्रे अर्धग्रहणाज्ञापकात् प्रगृह्यसंज्ञायां प्रत्ययलक्षणं न भवति इति ज्ञाप्यते। कथमिति वदामि। प्रथमतः सूत्रस्य अर्थं वदामि। ईदूतौ च सप्तम्यर्धे, सप्तम्यर्धे वर्तमानम् ईदूदन्तं प्रगृह्यं भवति इति सूत्रस्य अर्थः। उदाहरणं सोमो गौरी अधिश्रितः इति। गौरी शब्दस्य गौर्याम् इत्यर्थः। गौरी शब्दात्
सप्तम एकवचनस्य ङिप्रत्ययस्य सुपांसुलुक् इति लुकि गौरी इति भवति। इदानीं सप्तम्यर्थे विद्यमानम् ईकारान्तम् इत्युक्तौ गौरी शब्दः भवति इति कृत्वा ईदूतौ च सप्तम्यर्थे इति सूत्रेण गौरी शब्दस्य प्रगृह्य संज्ञायां प्लुत प्रगृह्याच नित्यमिति सूत्रेण प्रकृतिभावे गौरी अधिश्रितः इति रूपं भवति, यणादेशः न भवति। अत्र यदि लुक्यपि प्रत्ययलक्षणम् आश्रीयेत तदानीं सूत्रे अस्मिन् अर्थग्रहणं व्यर्थम्। ईदूतौ च सप्तमी इत्येव वक्तुं शक्यते, अथवा ईदूतौ च सप्तम्याम् इति वा। इदानीं किं भवति, गौरी शब्दात् सप्तम्येकवचनस्य लुक् कृतः यद्यपि तथापि प्रत्ययलोपे प्रत्ययलक्षणमिति शास्त्रेण प्रत्ययलक्षणमाश्रित्य सप्तम्यन्तमपि भवति। एवञ्च ईदूदन्तं सप्तम्यन्तञ्च शब्दस्वरूपम् इत्युक्तौ गौरी इति शब्दस्वरूपं भवति। एवञ्च तत्रापि प्रगृह्य संज्ञा सिद्धौ अर्धग्रहणं व्यर्थम्। अर्धग्रहणं व्यर्थं सत् ज्ञापयति न प्रगृह्य संज्ञायां प्रत्ययलक्षणं भवति इति। एवञ्च प्रकृते गौरी अधिश्रितः इत्यत्र सप्तम्याः लुक् कृतः इति कृत्वा प्रगृह्य संज्ञायां कर्तव्यायां प्रत्ययलक्षणं नास्ति इति कृत्वा सप्तम्यन्तत्वं न भवति इति कृत्वा ईदूतौ च सप्तमी इति शास्त्रेण प्रगृह्य संज्ञा न सिद्ध्यति इति कृत्वा अर्धग्रहणं स्वांशे चरितार्थम्। एवञ्च यदा प्रगृह्य संज्ञायां प्रत्ययलक्षणं नास्ति इति ज्ञापितं, कुमार्योरगारं कुमार्यगारं वध्वोरगारं वध्वगारम् इत्यत्र प्रगृह्य संज्ञापत्तिः दोषः नास्ति। कुतः इत्युक्तौ तत्र प्रगृह्य संज्ञायां कर्तव्यायां कुत्र कुमारी अगारा इत्यवस्थायां वधू अगारा इत्यवस्थायां प्रगृह्य संज्ञायां कर्तव्यायां प्रत्ययलक्षणं नास्ति इति कृत्वा तत्र ईदाद्यन्तत्वेपि द्विवचनान्तत्वाभावात् प्रगृह्य संज्ञा न प्रवर्तते, न कोऽपि दोषः। परन्तु न प्रगृह्य संज्ञायां प्रत्ययलक्षणं भवति इति ज्ञापयितुम् अर्धग्रहणं कर्तव्यं भवति अस्मिन् कल्पे। कुतः इत्युक्तौ द्वितीयपक्षपरित्यागे किं बीजमुक्तम् अस्माभिः? आद्यन्तवद्भावः आश्रयणीयः द्वितीयकल्पे, सः आद्यन्तवद्भावः नावश्यकः तृतीयकल्पे इति किल लाघवम् उक्तं। परन्तु अर्धग्रहण करण प्रयुक्त गौरवम् अस्मिन्नपि कल्पे वर्तते इति कृत्वा तृतीयपक्षोऽपि परित्यज्यते। इदानीम् अस्मिन् सूत्रे चतुर्थपक्षः उच्यते। ईदादिभिः द्विवचनं विशेषयिष्यामः, अर्थात् द्विवचनस्य ईदादयः विशेषणं विशेषणत्वात् येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः ईदाद्यन्तं यद्विवचनम् इति। ईदाद्यन्तद्विवचनेन शब्दस्वरूपं विशेषयिष्यते, अर्थात् शब्दस्वरूपस्य ईदाद्यन्तद्विवचनं विशेषणं विशेषणत्वात् तदन्तविधिः ईदाद्यन्तं यत् द्विवचनं तदन्तं यत् शब्दस्वरूपं तत् प्रगृह्य संज्ञकं स्यात् इति अर्थः लब्धः। इदानीं समन्वयः क्रियते, दोषोऽपि वार्यते। पचेते इति इत्यत्र पचेते इति शब्दः इदानीम् अस्माभिः दृश्यते। तत्र आतां प्रत्ययः कृतः, सः आते इति सञ्जातः।
अतः ईदाद्यन्तं यद्विवचनम् इत्युक्तौ आते इति। तदन्तं यत् शब्दस्वरूपं पचेते इति। अतः पचेते इत्यस्य प्रगृह्यसंज्ञा सिद्ध्यति। माले इति इत्यत्रापि न दोषः, प्रगृह्यसंज्ञा सिद्ध्यति। तत्र यद्यपि एकार एव द्विवचनं तथापि आद्यन्तवदेकस्मिन् सूत्रेण आद्यन्तवद्भावं स्वीकृत्य एकारान्तोऽपि द्विवचनं भवति। अतः एकारान्तं यद्विवचनं ये इति तदन्तं यत् शब्दस्वरूपं माले इति। अतः तस्य प्रगृह्यसंज्ञा सिद्ध्यति आद्यन्तवद्भावं स्वीकृत्य, तत्रापि न दोषः। कुमारी अगार इत्यत्र प्रगृह्यसंज्ञापत्तिः दोषः नास्ति। अयि भोः, कुमार्योः अगारं कुमार्यगारम् इत्यत्र कुमारी ओस् अगारासु इत्यवस्थायां सुपोधातु प्रातिपदिकयोः सूत्रेण ओस् प्रत्ययस्य लुक् कृतः। अत्र ईकारान्तं द्विवचनं नास्ति, सकारान्तमेव द्विवचनम्। अतः ईकारान्तं यद्विवचनं तदन्तं यत् शब्दस्वरूपम् इत्युक्तौ कुमारी इति न भवति। अतः तत्र प्रगृह्यसंज्ञापत्तिः दोषः नास्ति। अतः अयं पक्षः निर्दुष्ट इव दृश्यते, परन्तु अस्मिन्नपि चतुर्थपक्षे कश्चन दोषः अस्ति, सः प्रदर्श्यते मया। अशुक्ले वस्त्रे शुक्ले समपद्येतां शुक्ल्यास्ताम् इत्यत्र प्रगृह्यसंज्ञा प्रसंगः। शुक्ल्यास्ताम् इति शुक्ली आस्ताम् इति निरूपणे प्रथमतः शुक्ली शब्दः कथं सम्पन्नः इति वक्तव्यं। तस्मादपि पूर्वं शुक्ले इति पदं कथं सम्पन्नमिति अस्माभिः द्रष्टव्यम्। अयि भोः, शुक्लशब्दः नपुंसकलिङ्गशब्दः, तस्मात् औ प्रत्ययः शुक्ला औ नपुंसकाच्च इति सूत्रेण शीभावः, शुक्ला ई आद्गुणः शुक्ले इति। इदानीम् अशुक्ले वस्त्रे शुक्ले समपद्येताम् इत्यर्थे शुक्ले इति प्रथमा द्विवचनान्तात् कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति सूत्रेण, तत्रापि इदं वार्तिकं वर्तते, अभूत तद्भाव इति वक्तव्यम् इति। अभूत तद्भावार्थे कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति सूत्रेण च्वि प्रत्ययः शुक्ले च्वि अथवा शुक्ल ई च्वि इत्यवस्थायां च्वि प्रत्ययः तथित प्रत्ययः इति कृत्वा कृत्तद्धित समासाश्च सूत्रेण प्रातिपदिक संज्ञायां सुपोधातु प्रातिपदिकयोः सूत्रेण सुब्लुकी ई इत्यस्य द्विवचन प्रत्ययस्य लुकी शुक्ला च्वि इति जाते च्वि प्रत्ययोऽपि सर्वलोपी इति कृत्वा शुक्ला इति जाते अस्य च्वौ इति सूत्रेण ईत्वे शुक्ली इति जाते शुक्ली इति तथितान्तात् सुप्रत्यये च्वि प्रत्ययान्तस्य ऊर्यादि च्विडाचश्च इति सूत्रेण अव्यय संज्ञायाम् अव्ययादाप्सुपः इति सूत्रेण सुप्रत्ययस्य लुकी शुक्ली इति रूपं सम्पन्नम्। इदानीं पश्यामः शुक्ली आस्ताम् इत्यत्र अस्मिन् चतुर्थकल्पे प्रगृह्य संज्ञापत्तिः दोषः। ईदाद्यन्तं यद्विवचनम् इत्युक्तौ शी प्रत्ययः नपुंसकाच्च इति सूत्रेण औ प्रत्ययस्य शी आदेशः कृतः किल। एवञ्च ईदाद्यन्तं यद्विवचनं शी प्रत्ययः तदन्तं यत् शब्दस्वरूपं
शुक्ली इति शब्दस्वरूपम्। इदं वक्तव्यम् ईदाद्यन्तं द्विवचनम् इत्युक्तौ शी प्रत्ययः इत्युक्तं तदन्तत्वं तु प्रत्ययलोपे प्रत्ययलक्षणमिति प्रत्ययलक्षणेन वक्तव्यम्। एवञ्च ईदाद्यन्तं यद्विवचनं तदन्तं यत् शब्दस्वरूपम् इत्युक्तौ शुक्ली इति शब्दस्वरूपं भवति इति कृत्वा तस्य प्रगृह्यसंज्ञापत्तिः दोषः। अतः अयं चतुर्थपक्षोऽपि दुष्टः इति सोऽपि पक्षः त्यक्तः। परन्तु अत्र इदं विचारणीयं वर्तते, भोः शुक्ली इत्यत्र औप्रत्ययस्य शीभावानन्तरं तस्य सुपोधातुप्रातिपदिकयोः इति यदि लुक् क्रियते तदानीं प्रत्ययलक्षणेन ईदाद्यन्त द्विवचनान्तत्वं सम्भाव्येत। परन्तु शुक्ल औ च्वी इत्यवस्थायां प्रथमतः औ प्रत्ययस्य लुक् क्रियतां वा अथवा नपुंसकाच्च सूत्रेण शीभावः क्रियतां वा इत्युक्तौ अस्माभिः किमुच्यते, परत्वात् शीभावः कृतः इति। अतः अनन्तरं लुकि प्रत्ययलक्षणेन ईकारान्त द्विवचनान्तत्वात् प्रगृह्यसंज्ञापत्तिः दोषः तदवस्थः। परन्तु पूर्वपक्षी एवं वदेत्, अयि भोः नित्यत्वात् प्रथमतः लुक् क्रियते, तत्र शीभावे कृते अकृते च लुक् भवति। लुकि कृते तु शीभावः न भवति, प्रत्ययस्यैव औ प्रत्ययस्यैव अभावात्। अतः कृताकृतप्रसङ्गित्वं नित्यत्वम् इति न्यायेन प्रथमतः लुक् कुतो न भवति, तस्य आशयः अयं, यदि प्रथमतः लुक् क्रियते तर्हि ईकारान्तं द्विवचनं नास्ति इति तस्य आशयः। परन्तु इदं समाधानं शब्दान्तरस्य प्राप्नुवन्विधिः अनित्यो भवति इति। अतः इदम् अनित्यशास्त्रं, लुक्शास्त्रमपि अनित्यशास्त्रम्। अतः अनयोः शीभावलुक्शास्त्रयोः मध्ये प्रथमं किं भवति इत्युक्तौ परत्वात् शीभाव एव भवति। अतः परत्वात् शीभावे प्रत्ययलक्षणेन ईदाद्यन्त द्विवचनान्तत्वात् प्रगृह्यसंज्ञापत्तिः दोषः शुक्ल्यास्तामिति रूपं न सिद्ध्येत्। अतः चतुर्थपक्षे अयं दोषः वर्तते इति कृत्वा अयमपि पक्षः त्यक्तः। अन्ततः भाष्यकारैः इदमुक्तं तस्मादस्तु स एव मध्यमः पक्षः इति। ईदाद्यन्तं यद्विवचनं तत् प्रगृह्यं स्यादिति तस्य अर्थः अयमेव मुख्यः पक्षः सिद्धान्तपक्षः इति इदं सूत्रं सम्पूर्णम्।